सुप्रभातम्। स्वागतमत्र भवताम् सर्वेषाम् अस्मिन् संस्कृत वार्ता प्रसारणे। अहमस्मि पंकज कुमार मिश्रः, सम्प्रति अद्यतन वार्ताः। वित्त मंत्री अरुण जेटली अद्य राज्यानां वित्त मंत्रिभिः समं उपवेशनमेकं विधास्यति, यत्र शताब्दस्यास्य षोडशाब्दे एप्रिल मासात् जीएसटी इति नूतन वस्तु सेवा कर प्रणाल्याः प्रवर्तनस्य प्रारूपम् अवलम्ब्य परिचर्चिष्यते। वित्त मंत्री राज्य वित्त मंत्रिणां शक्त समितेः उपवेशनस्य आध्यक्ष्यं विधास्यति। पश्चात् राज्यानां वित्त मंत्रिणः नूतना प्रत्यक्ष कर व्यवस्था संबद्ध विषयेषु परस्परं चर्चिष्यन्ति। प्रशासनं नूतन वस्तु सेवाकर संबद्धं संविधान संशोधन विधेयकं संसदः प्रवर्तमान सत्रे एव प्रवर्तयितुं प्रयतिष्यते। विधेयकमेन गतवर्षे दिसंबर मासे लोकसभायां प्रस्तुतमासीत्। जम्मू कश्मीरे मुक्ति प्रशासनेन संयुति कार्यक्रमस्य क्रियान्वयनं निभालयितुं पञ्चसदस्यात्मकः मंत्री समूहः संघटितोस्ति। समूहस्यास्य अध्यक्ष्यं उपमुख्यमंत्रिणा निर्मल सिंहेन विधास्यते। बडगामे त्रिभिः पृथक्तावादि नेतृभिः एकस्याः जनसभायाः संबोधनस्य एकदिवसानन्तरं राज्य प्रशासनेन उदीरितं यत् समूहस्यास्य संघटनेन राज्ये विधि व्यवस्थायाः अनुपालनं सुचारुतया भविता। विदेश व्यवहार मंत्री सुषमा स्वराज ह्यः पञ्चदिवसीय यात्रा प्रसंगे जकार्ता नगरं प्राप्तवती। सा तत्र एशिया अफ्रीका देशीय सम्मेलनस्य षष्टि वर्ष पूर्तौ नव एशिया अफ्रीका सामरिक सहभागितायाः दशम वार्षिकोत्सवे च भागं ग्रहीष्यति। सुषमा स्वराज महाभागया साकं वरिष्ठ राजनयिकाः अपि वर्तन्ते। सा सम्मेलनक्रमे उभयपक्षीयायां बहुपक्षीयायां च परिचर्चायां भागं ग्रहीष्यति। सम्मेलनेऽस्मिन् त्रिपञ्चाशत् देशाः द्वाविंशति राष्ट्रप्रमुखैः साकं भागं गृह्णन्ति। प्रधानमन्त्री श्रीनरेन्द्रमोदी संसदि प्रवर्तमानम् आयव्ययाकलन सत्रं ध्यात्वा सम्मेलनेऽस्मिन् भागग्रहणाय नैव गच्छति। दिल्ली संस्कृताकादम्या नवदिल्ल्यां द्वारकोपनगरे गतसप्ताहे शनिवासरे संस्कृतसङ्गीतोत्सवः समायोजितः। सम्बद्धविवरणम् अत्र प्रस्तूयते। विगत शनिवासरे दिल्ली संस्कृत अकादम्या संस्कृत संगीतोत्सवः समायोजितः। संस्कृत गीत नृत्यान्वितः एतादृशः द्वितीयः कार्यक्रमोऽयम् अवर्तत। कलाकारैः संस्कृत गीतानि, कथक, भरतनाट्य नृत्यानि च प्रस्तुतानि। सुमधुरैः गीतैः ललितैः नृत्यैश्च दर्शकानां मनोरञ्जनम् अभवत्। अवसरे अस्मिन् नैके गण्यमान्याः समुपस्थिताः आसन्। यथा इतर हिंदी प्रदेशेषु क्षेत्रेषु हिंदी भाषां लोकप्रियां विधातुं हिंदी चलचित्राणां महत्वपूर्णां भूमिकां वर्तते, तथैव संस्कृत भाषायाः प्रचारार्थं गीत संगीत कार्यक्रमाः महत्वाधायी भूमिकां निर्वोढुं शक्यन्ते। संस्कृतं न केवलं बुद्धिजीविनां भाषा भवेत्, अपि तु जनचेतनया सह अस्याः भाषायाः संयोजनस्य आवश्यकता विद्यते। छायांकन कार्यार्थं राकेश कुमारेण सहकृतः निरञ्जन कुमारः, संस्कृतवार्ताः, डीडी न्यूज, नवदिल्ली। विश्व चतुरंग स्पर्धायां वारपंचकस्य विजेता विश्वनाथन आनंदः बुगार गाशिमोव वर्यस्य स्मृतौ समायोजितायां प्रवर्तमानायां वर्षीयायां शमकीर चतुरंग स्पर्धा मालिकायां पंचमे चक्रे शीर्षस्थानं भाजं अमेरिकादेशीयं वेस्लीसो इत्येनं पराजितवान्। अनारतं चतुर्वारं अनिर्णीत स्पर्धा परिणामानन्तरं आनन्दस्य अयं प्रथमो हि विजयो वर्तते। स्पर्धायामसौ साम्प्रतं तृतीयं स्थानं भजते। जापान देशस्य मैग्लेव रेलयानेन गतवासरे स्वीय गतेः अभिनवमेकं कीर्तिमानं स्थापितम्। फूजी पर्वतं निकषा परीक्षणावधौ अस्य रेलयानस्य गतिः प्रतिहोरा 3.6 किलोमीटर मितात्मिका आकलिता।
केन्द्रीय जापान रेल विभागीयेन संचालकेन प्रोक्तं यत् इतः प्राक् प्रतिहोरा 90.5 किलोमीटर मितात्मकं कीर्तिमानं सर्वोच्चस्थाने अवर्तत। अनेन सहैव सम्पन्नतामाप्नोति संस्कृत वार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत्तावत् शुभं मङ्गलम्।